दशमस्कन्धः अतैकोननवतितमोऽध्यायः 89th chapter from sloka 51. तमस्सु घोरं गहनं कृतं महत् निदारयद्भूरितरेण रोचिषा मनोजवं निर्विविशे सुदर्शनम् गुणच्युतो रामशरो यथा जमुः पारेण चक्रानुपथेन तत्तमः परं परं ज्योतिरनन्तपारम् समष्टुबाणं प्रसमीक्ष्य फाल्गुनः प्रताडिताक्षोपितदेक्षिणी उभे ततः प्रविष्टः सलिलं नभस्वता बलीयसैजद्बृहदूर्मिभूषणम् मुद्राद्भुतं वैभवनं द्युमत्तमम् राजन्मनिस्तम्भसहस्रशोभितम् तस्मिन्महाभीममनन्तमद्भुतम् सहस्रमूर्धन्यपनामणिद्युभिः विघ्नाजमानं द्विगुणोल्बणेक्षणम् हिताचलाभं शितिकण्ठजिह्वम् शतद्भोगसुखासनं विभुम् महानुभावं पुरुषोत्तमोत्तमम् सान्द्राबुदाभं सुपिशङ्गवाससम् प्रसन्नवक्त्रं रुचिरायते क्षणम्
मणिव्रात किरीट कुंडल प्रभा परिक्षिप्त सहस्र कुंतलम् चार्वष्टभुजं स कौस्तुभम् श्रीवत्सलक्ष्मं मनमालयावृतम् सुनंदनंद प्रमुखैः स्वपार्षदैः शस्त्रादिभिर्मूर्तिधरैर्निजायुधैः पुष्ट्याश्रिया कीर्त्य जयाखिलर्दिभिः सेव्यमानं परमेष्टिना पतिम् भवन्त आत्मानमनन्तमच्युतो च तद्दर्शन जात साध्वसः तावाह भूमा परमेष्टिना प्रभुः श्रद्धाञ्जलि सस्मितमूर्जया गिरा विदात्मजा मे युवयोर्दिदृक्षुणा उपनीता भुवि धर्मगुप्तये अवतीर्णाववनिर्भरासुरान् हत्वेह भूयस्त्वरयेतमन्ति मे पूर्णकामावपि युवां नरनारायणा वृषीये
धर्ममाचरतां स्थित्यै ऋषभो लोकसङ्ग्रहम् इत्यादिष्टौ भगवता तौ कृष्णो परमेष्टिना ओमित्यानम्य भूमानम् आदाय द्विजदारका ततां स्वकं धाम सम्प्रहृष्टौ यथागतम् विप्राय ददतुः पुत्रान् यथा रूपं यथा वयः पिताम्य वैष्णवं धाम पार्थः परमविस्मितः किञ्चित् पौरुषं पुंसा मेने कृष्णानुकम्पितम् इतीदृशान्यनेकानि वीर्याणीह प्रदर्शयन् बुभुजे विषयान् ग्राम्यान् ईजे चात्युर्जितैर्मखैः प्रभवर्षाखिलान् कामान् प्रजासु ब्राह्मणादिषु यथा कालं यथैवेन्द्रो भगवान् श्रेष्ठमास्थितः नृपानधर्मिष्ठान् घातयित्वा अर्जुनादिभिः मन्दसा वर्तयामास धर्मं धर्मसुतादिभिः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे द्विजकुमारालयनं नाम 89तमोऽध्यायः।
Viva